इदानीं प्राक् शोधकक्षा प्रचलिताः सन्ति। तस्मिन्नेव प्रसंगे संयोजक महोदयेन अस्माकं कृतेपि कक्षा दत्ता अस्ति। तर्हि विषयाः सर्वैः जानन्ति। तस्मिन् विषये अद्य कक्षा भवति, सर्वैः ज्ञायते। तर्हि तद् वक्तव्यस्य आवश्यकता नास्ति। प्रसंगे एव इदानीमेव बहुविलम्बः जातः, प्रसंगे एव अनुसरामः। जगति प्राणिनां चेष्टा सर्वा अपि मुख्यतया सुखप्राप्ति दुःखनिवृत्ति वा लक्ष्यीकृत्यैव प्रवर्तन्ते। तत्सम्पादने च प्राणिनां नैसर्गिकी प्रवृत्तिर्दृश्यते। तच्च प्रयोजनं लौकिकेन अलौकिकेनापि साधनेन अवाप्तुं शक्यते। तत्र विशेषः लौकिकोपायैः उपलभ्यमानं सुखं दुःखहानं वा अनियतम् अध्रुवं सातिशयं च लोके हि सुखम् अभिलष्य चंदनादि साधनानि सततं संसेवमानोऽपि पुरुषः न ततः संतृप्यन्ति। यथा श्वेतरो उपनिषदि वर्णयन्ति, अमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते यनाय इति श्रुतेः अनन्तरम् आत्मतत्त्वदर्शनस्य प्राप्त्युपायाः श्रवण कणादस्य अक्षपादस्य व्यासस्य कपिलस्य च पतंजलेर्जैमिनेश्च दर्शनानि षडेव हि। इत्युक्ते आस्तिक दर्शनानि षड्संख्यकानि प्रवर्तन्ते। वेद बाह्यान् उपायान् अवलंब्य परम पुरुषार्थस्य समवाप्तिम् अनुमन्यमानाः नास्तिकास्तु पृथक् प्रस्थान प्रवर्तयां बभूवुः। वेद प्रामाण्यम् अनभिप्यगच्छतां तेषां विचारधारा नास्तिक दर्शनानि इति व्यपदेशं लभ्यन्ते। तानि चार्वाक दर्शनं, बौद्ध दर्शनं, जैन भेदेन त्रिधाः भवन्ति। तच्च बौद्धाः पुनः चतुः भेदाः कृताः सन्ति। तच्च भेदं माध्यमिक, योगाचार, शौत्रांतिक, वैभाषिक भेदेन क्रियते। तच्च प्रथमतया वेदम आधारीकृत्य ये आस्तिक दर्शनानि सन्ति
तस्मिन्नेव दर्शने वैशेषिक दर्शनस्य किंचित वैशिष्ट्यम् अहं वक्तुमिच्छामि। वैशेषिक दर्शनस्य आद्य प्रवर्तकः महर्षि कणादः एषः कश्यप गोत्रजः, एतेषां गोत्रः कश्यपः भवति। ते मिथिला देशवासी आसीत्। रथ्यायां निपतितान् तण्डुलकणान् आदाय प्रत्यहं कृताहारस्य कपोतिं वृत्तिम् अनुतिष्ठतः। अस्य महर्षे कणादः इति संज्ञा ज्ञातमस्ति। महेश्वरः उलूकरूपेण प्रत्यक्षीभूय पदार्थषट्कं कणादाय उपदिदेश। ततः सः महर्षिः लोकानुकंपया वैशेषिक सूत्रं विरचितवान्। अतः इदं दर्शनं वैशेषिक दर्शनमपि उच्यते, औलूक्य दर्शनमपि बोध्यते। तच्च दर्शनं महर्षि कणादेन सूत्र रूपेण परिगणितमस्ति। तच्च 10 अध्यायेषु प्रविभक्तानि सन्ति। तत्र प्रथमाध्यायस्य प्रथमे प्रत्येक अध्यायेषु आहनिकं द्वयं विद्यते। तच्च प्रथमम् अध्याये प्रथम आहनिके प्रथमं सूत्रमस्ति, अथातो धर्मं व्याख्यास्यामः। प्रथमं सूत्रम् अस्ति। तस्मिन्नेव प्रसंगे वैशेषिक दर्शने च आचार्याः तान् मतम् अनुसृत्यैव बहवः ग्रन्थाः प्रचलिताः सन्ति। तस्मिन्नेव प्रसंगे कश्चन आचार्याणां किं ग्रन्थमस्ति, के आचार्याः किं ग्रन्थाः लिखिताः प्रवर्तकाः भवन्ति, तान् नामानि अहम् अवलोकयामि। तच्च भवति वैशेषिक सूत्रं सर्वैः ज्ञायते महर्षि कणादः। तदनन्तरं तदुपरि भाष्यं लिखितमस्ति, तस्य नाम अस्ति प्रशस्तपाद भाष्यम्। तस्य अपरं नाम अस्ति ग्रन्थस्य पदार्थ धर्म संग्रह। तस्य रचयिता प्रशस्तपादाचार्यः भवन्ति। अनन्तरं तस्मिन्नेव प्रसंगे व्योमवती एकं ग्रन्थमस्ति। तस्य ग्रन्थकारः भवन्ति व्योमशिवाचार्यः। तदेव परंपरायां किरणावली एकं ग्रन्थमस्ति। तद् किरणावल्याः व्याख्यातारः सन्ति उदयनाचार्यः। अनन्तरं न्यायकन्दली अस्ति। न्यायकन्दल्याः श्रीधराचार्यः। अनन्तरं न्यायलीलावती श्रीवल्लभाचार्यः। तदनन्तरं किरणावली प्रकाशः, लीलावती प्रकाशः, वर्धमानोपाध्यायः। अनन्तरं सप्तपदार्थी शिवादित्यः, आचार्यः शिवादित्यः। अनन्तरं पंजिका एकं ग्रन्थमस्ति। तस्य लेखकः राजशेखर सूरिः। अनन्तरं कदली टिप्पण्यं नरसिंहचन्द्र सूरिः। कंदली ग्रंथमुपरि एका टीका विद्यते, कुसुमोद्गमः। तस्य लेखकः शिडिल ओमिदेवः। अनन्तरं तस्मिन्नेव प्रसंगे तस्मिन्नेव परंपरायाम् आचार्यः शंकरमिश्रः, तेपि मिथिलादेशवासिनः। तेषां ग्रन्थमस्ति कणादरहस्यं न्यायलीलावती कंठाभरणम्। तस्मिन्नेव प्रसंगे तत्र किरणावली रहस्यं
मथुरानाथ तर्कवागीश केचन एतादृशमेव परंपरायां नामानि लेखकाश्च स्वीकृत्य अहं भवद्भिः सर्वेषां पार्श्वे तत्र उक्तवान्। अनन्तरं वैशेषिक शास्त्र अनन्तरम् आस्तिकेव दर्शने न्यायदर्शनस्य तस्मिन्नेव प्रसंगे किञ्चित् वदामि। न्यायदर्शनस्य प्रवर्तकः महर्षिः महर्षि गौतमः, तस्य अपरं नाम आन्वीक्षिकी एतादृशी उच्यते। भगवान् दत्तात्रेयः अलर्काय प्रहलादादिभ्यश्च उपदिदेश इति स्मर्यते। षष्ठे अर्त्रे परत्वं वृत्तयः प्राप्तः अनसूयया आन्वीक्षिकीम् अलर्काय प्रहलादादिभ्यश्च उचितवान्। न्यायदर्शने अत्र प्रतिपादित विचाराः उपनिषत्सु पुराणादिषु च उपलभ्यन्ते। आस्तिक दर्शनेषु युक्ति प्रधानम् इदं न्यायदर्शनं महर्षि गौतमः व्यरचयत्। अनेन प्रणीतं न्यायसूत्रजालं 5 अध्यायेषु विभक्तमस्ति। तर्हि प्रत्येक अध्यायेषु आह्निकं द्वयमपि भवति। कदाचित् एतादृशी श्रूयते वेद व्यास परम नाम ध्येयम्। महर्षि गौतमस्य अपर नाम वेद व्यास अपरम नाम एतादृशी श्रुति परंपरायां श्रूयते। कृष्ण द्वैपायन महर्षि गौतमेन संगच्छते यद अनेन जीव ब्रह्मणोः भेदः तर्केण प्रतिपादितम् इत्यस्य मुखं नावलोकयिष्यामि इति। तावदेव गौतमेन महर्षिणा व्यासस्य अवलोकनार्थं पादः प्रसारितः। ततः पादेः चक्षुः संजातम्। ततश्च व्यासः गौतम अक्षपादनाम्ना स्तुतवान् इति ऐतिह्यं श्रूयते। ततः प्रवृत्ति गौतमस्य अक्षपादनाम्ना प्रसिद्धिः अभूत्। तत्प्रणीतं न्यायदर्शनम् अक्षपाददर्शनम् इति व्यवह्रियन्ते। न्यायदर्शन कृतः गौतमस्य अक्षपादनाम्ना उल्लेखः बहुत्र वार्तिकादि ग्रंथेषु दृश्यते। यथा एकं श्लोकमस्ति, यदक्षपादः प्रवरो मुनीनां ससाम शास्त्रं जगतो जगाद कुतार्किक ज्ञान निवृत्ति हेतु करिष्यते तस्य मया निबद्धः। इदं न्यायवार्तिक टीकायां तत्र लिखितमस्ति इदं श्लोकमस्ति। अनन्तरं न्यायदर्शनेपि यथा वैशेषिक दर्शनवत् परंपरा विद्यते शास्त्राणाम् उत्तरोत्तर आचार्याणां, तादृशी परंपरा न्यायशास्त्रेपि विद्यते। तस्मिन्नेव परंपरायां सूत्रं भाष्यम् अन्यानि ग्रन्थानि विरचितानि वर्तन्ते। तद् सिंहावलोकनम् अस्माभिः क्रियते। न्यायसूत्रं महर्षि गौतमेन विरचितमस्ति। तद् न्यायसूत्र उपरि भाष्यमपि अस्ति। तद् भाष्यं न्यायभाष्यम् इति उच्यते। वात्स्यायनेन न्यायभाष्यं लिखितमस्ति। तदनन्तरं न्यायवार्तिकं ग्रन्थमस्ति। न्यायवार्तिक ग्रन्थस्य ग्रन्थकारः उद्योतकरः भवन्ति। न्यायवार्तिक उपरि एका टीका लिखितमस्ति, न्यायवार्तिक तात्पर्य टीका। स अपि स्वतंत्र ग्रंथ रूपेण व्यवहारे प्रचलिताः सन्ति। तस्य लेखकः उद्योतकरः भवन्ति। अनन्तरं ग्रन्थः अस्ति न्यायसारः।
न्यायसारस्य ग्रंथकारः भाशरवर्ग्यः। अनन्तरं तात्पर्य परिशुद्ध न्यायवार्तिक तात्पर्य टीका यद् विद्यते तर्हि तदुपरि तात्पर्य टीका परिशुद्धि अनन्तरं कुसुमांजलि न्याय कुसुमांजलि बहु प्रसिद्धं न्याय दर्शनस्य ग्रंथं विद्यते। ईश्वर साधयितुम् इमं ग्रंथं भवति। अनन्तरम् आत्मतत्व विवेकः आचार्य उदयनाचार्येण त्रिषु लिखितं भवति। अनन्तरं न्यायमंजरी एकं ग्रंथमस्ति न्यायमंजरी न्यायकलिका तेषां लेखकः जयंत भट्टः। तस्मिन्नेव प्रसंगे अग्रे तार्किक रक्षा एकं ग्रंथमस्ति तस्य लेखकः वरदराजः। तदेव अस्मिन्नेव प्रसंगे अग्रे ग्रंथमस्ति सर्वैः जानन्ति तर्कभाषा इति ये एमए कुर्वन्ति अनन्तरं प्रारम्भे एव तर्कभाषायाः अध्ययन अध्यापनादिकं बहुत्र विद्यन्ते तेषां लेखकः केशवमिश्रः। अस्मिन्नेव परम्परायां न्यायसूत्रवृत्ति तस्य लेखकः के विश्वनाथः इति। कणाददर्शनस्य परिचयः दत्तमस्ति गौतम दर्शनस्य परिचयः दत्तमस्ति। तस्मिन्नेव प्रसंगे अग्रे गच्छामश्चेत् सांख्य दर्शनमस्ति आस्तिक दर्शनं सांख्य दर्शनं। सांख्य दर्शने भगवान् कपिलः सांख्य मतस्य प्रवर्तकः विद्यन्ते। ततः आसु परिपंच सिख प्रवृत्ति शिष्य परंपरया ईश्वर कृष्णः शास्त्रम् एतत् प्राप्तवान्। तेन रचितः ग्रंथः सांख्यकारिका। सांख्य दर्शने पंचविंशति तत्त्वानि विद्यन्ते। तत्र श्लोकमस्ति मूल प्रकृतिरविकृति महदाद्या प्रकृतयः विकृतयः सप्त षोडश कस्तु विकारः न प्रकृति न विकृति पुरुषः। अस्मिन्नेव दर्शने परंपरा तत्र ग्रंथानां विद्यते लेखकाश्च विद्यते एतादृशी भवन्ति। अग्रे गच्छामश्चेत् तर्हि योग दर्शनम् तदपि दर्शनम् आस्तिक दर्शनं स्वतंत्र रूपेण विद्यन्ते। भगवान् हिरण्यगर्भः योगस्य आदिमः वक्ता भगवान् हिरण्यगर्भः विद्यन्ते। हिरण्यगर्भ इति कपिलस्य संज्ञा भेदः। महर्षि कपिलः तेषां संज्ञा हिरण्यगर्भः इति उच्यन्ते। हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः सांख्ये पंचविंशति तत्त्वानि सम्यक् वृतानि योगे तु तत्त्वानाम् उपलभ्यम् उपायो विवृतः। कालक्रमेण योग विद्या दुरधिगता बभूव। ततः परमकारुणिकः भगवान् पतंजलिः योग विद्यां सूत्र रूपेण निबद्धं कृत्वा तत्र प्रसारः एतादृशं कृतम् अस्ति। तस्मिन्नेव योग दर्शने परंपरायामपि योग भाष्यम् अन्यानि ग्रंथानि तत्र विरचितानि वर्तन्ते। अग्रे गच्छामश्चेत् तर्हि योग दर्शन अनन्तरं मीमांसा दर्शनम्। तर्हि मीमांसायां पूर्वमीमांसा उत्तरमीमांसा भेदेन द्विधाः विभक्तं जायते। तत्र पूर्वमीमांसा ग्रंथम् इदानीम् अस्माभिः उच्यते। भगवान् ब्रह्मा शास्त्रस्य अस्य आद्यः प्रवर्तकः। पूर्वमीमांसा दर्शनस्य आद्यः प्रवक्ता भगवान् ब्रह्मा एव सन्ति। ततः प्रजापति इंद्रादिशिष्य परंपरया महर्षि जैमिनिः शास्त्रम् एतम् अधिगतवान्। ब्रह्मा प्रजापतये मीमांसां प्रवाच सः अपि इंद्राय स च
वसिष्ठाय सोपि पराशराय पराशरः कृष्णद्वैपायनाय सोपि जैमिनी जैमी जैमीनये महर्षि जैमिनिः स च सूत्रेषु उपनिबद्धवान्। जैमिनी प्रणीतं पूर्वमीमांसा शास्त्रं षोडश अध्यायात्मकं वेद विहित धर्म विचार परम विद्यते। तत्र देवता कांड अपर अभिधम संकर्ष कांडम अध्याय चतुष्टयात्मकम उत्सृज्य द्वादश अध्यायात्मकस्य पूर्वमीमांसात्वं प्रथितं परिलक्ष्यते। तर्हि द्वादश विधम मीमांसा द्वादश अध्याये न विभक्तं परिगणितम् अस्ति मीमांसा शास्त्रम्। अस्मिन्नेव शास्त्रे बहु विचाराः बहु ग्रन्थाः लिखिताः वर्तन्ते। तत्र अन्यानि आचार्याणि सन्ति, अन्यानि ग्रन्थानि विरचितानि विद्यन्ते। अस्मिन्नेव प्रसंगे आस्तिक दर्शनेषु मीमांसायाम् उत्तर मीमांसा इत्युक्ते वेदांत शास्त्रम् वेदांत दर्शनम्। तस्मिन्नेव वेदांत दर्शने भगवतः नारायणात् पद्मभुः आदि शिष्य परंपरया महर्षि व्यासः वेदांत विद्याम् अवाप्य सूत्रेषु उपनिबद्धवान्। यथा श्लोकमस्ति नारायणं पद्मभुवं वसिष्ठं शक्तिं च ततपुत्र पराशरं च व्यासं सुखं गौणपदकं महान्तं गोविंद योगीन्द्र मथास्य श्रीश्यं श्री शंकराचार्य मथास्य पद्मं पादं च हस्तामलकं च शिष्यं तंत्रोटकं वार्तितकारमन्यं स्मद्गुरु संततमानतोऽस्मि। वेदांत प्रतिपादित ब्रह्म विचार पराणि इमानि सूत्राणि ब्रह्मसूत्राणि तेषां नाम ब्रह्मसूत्राणि इति प्रसिद्धानि। ते चतुर्षु अध्यायेषु विभक्तानि भवन्ति। तस्मिन्नेव वेदान्तेऽपि बहवः भेदाः विद्यन्ते। तत्र अद्वैतवादिनः द्वैतवादिनः शुद्धाद्वैतवादिनः द्वैताद्वैतवादिनः आचार्याः भिन्नाः भिन्नाः विद्यन्ते। तस्मिन्नेव परंपरायां बहूनि ग्रन्थानि विरचितानि जायन्ते। लेखकाश्च भिन्नाः भिन्नाः विद्यन्ते। तस्मिन्नेव प्रसंगे गम्यते चेत् बहुविध कालं गच्छन्ति। तत्र कालम् अपि अधिकं जातम्। अतः अन्यद् विशेष चर्चा अपरस्मिन् दिने भविष्यति। अस्मिन्नेव प्रसंगे हम नास्तिक दर्शनमपि विरचितानि भवन्ति। तस्मिन्नेव नास्तिक दर्शनेपि प्रसिद्धं मतं चार्वाकमतम् अस्ति इति श्रूयते। जनाः अपि व्यवहारे चार्वाकमतम् अनुसृत्यैव व्यवहरन्ति। परन्तु तत्तत् सिद्धान्तानुसारेण स्वकीयं मते गच्छन्ति। एतादृशी व्यवह्रियन्ते। चार्वात्मक मतं बृहस्पति शिष्यः इत्युक्ते गुरुणां गुरु बृहस्पति भवन्ति, परन्तु ते न भवन्ति इत्युक्ते अपरः बृहस्पति। ते नास्तिक शिरोमणिः इति उच्यन्ते। तेषामेव नाम ते एव महर्षिः चार्वात्मक मतम् अवलंबितं भवन्ति। तत्र एतादृशी परंपरा विद्यते। अहं वदामि देवानां शत्रवः दैत्याः यदा वेदमार्गम् अनुसृत्य तपसा आवृत्या आसन् तदा तान् हन्तुम् अक्षमाः देवाः भगवन्तं शरणं गताः। भगवान् विष्णुः स्वशरीरतः माया मोहं सृष्ट्वा ततः दैत्यान् नास्तिकान् उपदिदेश। तदुपदेशेन प्रभाविताः दैत्याः वेदमार्गं बहिष्कृत्य नास्तिकम् अनुसस्नुः पराजयन्त प्राप्नुवन्। तादृशं
मतं चार्वाक मतं विद्यते। एका समाजे ही सुक्ति विद्यन्ते, यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् भस्मीभूतस्य देहस्य पुनरागमनं कुतः इति एतादृशैः व्यवहारे श्रूयन्ते। तस्मिन्नेव प्रसंगे नास्तिक दर्शनेषु बौद्धमतमपि विद्यते। बौद्धमतेपि माध्यमिक योगाचार सौत्रांतिक वैभाषिक संज्ञाभिः प्रसिद्धाः चतुर्विधाः बौद्धाः विभज्यन्ते। यथा क्रमं भवति सर्वशून्यत्व, बाह्यार्थ शून्यत्व, बाह्यार्थ अनुमेयत्व, बाह्यार्थ प्रत्यक्षत्ववादान् आतिष्ठन्ते। यद्यपि भगवान बुद्धः एक एव तेषां बोधयिता, तथापि बोधव्यानां बुद्धिभेदात् चातुर्विध्यं कृतमस्ति। यथा गतस्तुमर्कः इत्युक्ते जार चौर अनुचारादयः स्व इष्ट अनुसारेण अभिसरण परस्वहरण सदाचरणादि समयं बुध्यन्ते। ते स्वलक्षणं ते बुध्यन्ते च बौद्धाः चतुर्विधा भावनया परम पुरुषार्थं कथयन्ति। सर्वं क्षणिकं क्षणिकं एतादृशं, दुःखं दुःखं, स्वलक्षणं स्वलक्षणं, शून्यं शून्यम् इति भावना चतुष्टयम् उपदिष्टं द्रष्टव्यमस्ति। सर्वदर्शन संग्रह ग्रंथमस्ति। तस्मिन्नेव ग्रंथे अस्य विस्तृत व्याख्यानं तत्र दत्तमस्ति। अस्मिन्नेव प्रसंगे बौद्धानन्तरं नास्तिक दर्शनं जैनमतमपि विद्यन्ते। जैनमतेपि सर्वज्ञः जीतरागादिदोषः त्रैलोक्यपूजितः यथा स्थितार्थवादी च देवः अर्हन् परमेश्वरः। तेषां कृते तत्र अर्हन् इति संज्ञा दत्तमस्ति। सैव परमेश्वरः इति कथ्यन्ते जैनाः इति जैनानां मतमस्ति। अत्र रत्नत्रय पदभेदनीयतया प्रसिद्धानि सम्यक् दर्शन, सम्यक् ज्ञान, सम्यक् चरित्राणि एतेषां मोक्षमार्गः भवन्ति। जीवः अजीवः, अश्रवः श्रवरः, संवरः, निर्जराः, बन्धः मोक्षः इति सप्ततत्त्वानि, पुद्गलः, धर्मः, अधर्मः, आकाशः, कालः इति पंचधा अजीवतत्त्वञ्च जैनाः अंगीक्रियन्ते। तर्हि जैनमतेपि बहुविध ग्रंथानि विद्यन्ते। तेषामेव ग्रंथे भिन्न भिन्न दर्शना, भिन्न भिन्न ग्रंथानि, भिन्न भिन्न आचार्याः अपि विद्यन्ते। तद् तस्मिन् प्रसंगे गम्यते चेत् विस्तृतं ज्ञानं भविष्यति इति सामान्यतया यद् विषयः दत्तमस्ति तस्मिन्नेव विषये एतादृशं व्याख्यानं प्रचलितमस्ति। विशेषज्ञानस्य यदि आवश्यकता अस्ति चेत् तर्हि भिन्न भिन्न मतम् अवलम्ब्य तत्र भिन्न भिन्न दर्शनस्य ज्ञानं करणीयं। भिन्न भिन्न आचार्याणां पार्श्वे गत्वा ज्ञानं कर्तव्यमस्ति। सामान्यतया दर्शनस्य एतादृशी परिचयः विद्यन्ते। अस्मिन्नेव प्रसंगे बहुविध कालः यापितः। कश्चन मम कृते अपि त्रुटयः जायन्ते, तत्र लिंक न गतं। तर्हि आचार्य ये संयोजक महोदयाः भवन्ति तेषां प्रकोष्ठे आगत्य, इत्युक्ते आचार्यैः उक्तं बहवः इच्छुकाः छात्राः तत्र अभिलषितः सन्ति।
तर्हि आगच्छन्तु मम प्रकोष्ठे तत्र व्याख्यानं पददातु। आगमनेपि इदानीम् अहं तत्र विश्वविद्यालये एव अस्मि। विश्वविद्यालयस्य मुख्यद्वारसमीपे अद्य किञ्चित् आगजनीकार्यं जनैः कृतमस्ति, तत्रापि बाधाः जायन्ते। तर्हि भिन्नरूपेण ऋजुमार्गेण मया मिथिला विश्वविद्यालयं गत्वा तत्र अन्यत् उपायं कृत्वा तेषां प्रकोष्ठे आगतवान्। तर्हि अस्मिन्नेव प्रसङ्गे संयोजक महोदयः, मम मित्रमणयः, भ्राताः यदुवीर स्वरूप शास्त्री महोदय अस्माकं कृते अवसरः दत्तं। तेषां कृते साधुवादान् वितीर्य अहम् एतावत्पर्यन्तं व्याख्यानं दत्तमस्ति। तर्हि एतावत्पर्यन्तमेव इति शं सर्वे एवं आचार्येभ्यः धन्यवादाः।